Perfect. Okay. Spotlight and okay, we'll get started. First of all, thank you all for coming and joining this amazing solar eclipse chanting. Mantra snana, as we call it in Sanskrit. Mantra is a Sanskrit word for an energized sound. Any sound that is energized with or infused with consciousness is called mantra. In Sanskrit, the definition of mantra says mananat trayate iti mantraha. That which helps you cross over the mind realm. Mananat trayate iti mantraha, which helps you save yourself from repetition. Mind means repetition, thoughts, likes, dislikes, emotions. All of these are the manifestation in the mind fields, right? So, anything that helps you cross over or save you from the repetition is called mantra. Snana means to take a shower, to take a bath. So mantra snana actually stands for a shower of sound bath. That's probably the closest I can tell in English. So during the solar eclipse, Gurudev Shri Shri Ravi Shankar says it's one of the best thing we can all do is to listen to chants, listen to ancient chanting, mantras. That's what we call it, right? So before I go into why we are doing this, I'll just introduce myself. My name is Arvind Venkatachalam. I'm a volunteer with the Art of Living Foundation. I've been with the foundation for the last 15 years. I teach some of the Part 1 programs, such programs that we offer in the Art of Living Foundation. If you're all interested in any of the courses, and if you haven't done the Sudarshan Kriya or any of these techniques, please do contact me. You can type into your chat. We have a few admins and co-hosts who will be answering your questions. So Srinath and Ranga are going to be helping out over here. So please answer questions, Ranga and Srinath. I got into mantras and I got into chanting, Vedic chanting, in the last 10 years after I started my spiritual journey with Gurudev. Before that, I just know these mantras exist and they all do it in the temples in India, back in India, here in the US, North America, everywhere around the world. I know mantras are meant for, the gods and the devas and the devis, but I did not know how to chant it myself, nor did I know the meaning, nor did I connect with it. But the moment I started on my spiritual journey and I started to go inward more than outward, these mantras, when I started listening to them, they made a huge impact on me. It has though felt that I know these things. I've heard them before. This is not foreign to me. These are not new. And the impact on your body, on your mind are really palpable. So, what the great saints and rishis and the ancient seers have been saying for ages were actually true. I got to know it only like probably 10 years back. And then I went and approached teachers who could teach me. I learned it properly with them, following the rules, following the yamas and the niyamas of how to learn and chant the mantras. And for a very long time, I was just chanting for myself. Like I would do my own puja with the mantras, with doing all of this. But when COVID came, that is the time I was kind of forced, you can say, or very intuitively, I know I should start teaching it. I should share this with the outer world. So I started Vedic chanting classes for adults who are interested in learning mantras during the COVID time, because everyone were caught in the grip of, will I get COVID, death, this virus, right? So mantras are a good way to remove that impression of negative
negativities. So I started class, and ever since COVID 2020, I've been teaching these Vedic chanting classes for the last 5 years. So we have already finished like 4 or 5, 6 batches. 6 batches currently going on. And one way that we thought we could help out during some of these of our Vedic chanting class is to chant for the public, like chant it out for the people, like chant for the world. And what better way to do this during some of these natural phenomenons, solar eclipse, lunar eclipse, uh, festivals. Like there are so many festivals like Mahashivratri, Navratri, Ganesh Chaturthi. These are the chants that we are learning for these deities. Like let's put these, let it do it publicly for out there. And we started marketing these, not marketing, we just started sharing these sessions with outer folks. Like you can also come and join us and listen to these chants. And since I'm following Gurudev Shri Shri Ravi Shankar, he very clearly says the best thing one can do during a solar eclipse or a lunar eclipse is to listen to mantras or chant mantras, do japa or meditate. Be in silence and meditate. These are some of the best things to do, right? So that is the reason why we started doing these sessions where people can join in order to be part of this chanting session. And he also says when a lot of people come together in order to uplift the society and do things together, it's no more a ordinary session. It becomes a yajna. Yajna means homa. It becomes a beautiful devotional activity that we do in order to uplift group consciousness. It's not about me or mine anymore. It's about uplifting the entire group consciousness, whoever joins during the session. So that is the why of why we are doing this session, right? Now a little bit about solar eclipse. So solar eclipse is a time when the sun, moon, and Earth are in a straight line. I don't have to take a science class. Every one of us knows what happens during solar eclipse. I will probably talk about the spiritual aspect of solar eclipse. So when these three physically manifested entities, the sun, moon, and the earth, you can literally see them. And we are inside the earth, so we know how the earth is. We see the moon, we see the sun. When they are in a straight line, what happens is the energy aligns in certain way that a portal opens up in the subtle realm. Right? Maybe we should talk a little bit about the realms before I start about what these subtle realms are. So in the ancient science, in the Vedas, it is said that there are so many realms of existence. The earth is one realm of existence, which is called Bhuloka. In Sanskrit, we call it Bhuloka. Above the earth is the realm of existence where the planets are there. The sun, the moon, Jupiter, Saturn, Mercury, Mars, Venus, Neptune, Uranus, Pluto, new planets, the temporary moon which is going to come and was there. All of that is there in another realm of existence above the Bhuloka. In Sanskrit, we call it Bhuvarloka. So for people who know this and all that, we understand this. So there is another realm of existence over there. So maybe there are living beings over there. Maybe there are living entities at these level of existence. We don't know. Maybe when Elon Musk goes and colonize Mars, we will probably get to know and meet them, right? So we don't know. Maybe they are there. Another realm of existence, even beyond the realm of the planets, are where the constellation and the stars are. We see the stars, they are so far away, different galaxies, different systems and all that. That is another realm of existence called the Svargaloka. Right? So these are the physically manifested lokas that we understand and we see. The three lokas, Bhur, Bhuva, Swa. Swarga, short, Swa. Now the Shastras say there are beyond that, there are so many other lokas, at least 4. They are called Maharloka, Janarloka, Tapaloka, Satyaloka. These 4 lokas beyond the Swargaloka and the constellations are not manifested world, meaning you can't reach it in using your body.
Only light bodies can go there. This is where we call the angels come from, all of those things. Light beings can go there and all that, right? So leaving all these, and also, there are seven lokas, including the earth, that goes up, and there are seven lokas that go down. We call it talas. So we don't have to go into too much of those details, because for the eclipse, we are only dealing with the first two lokas, Bhuloka, Bhuvarloka. So a solar eclipse is a phenomenon that happens at the Bhuvarloka, where the planets are revolving and rotating the sun, right? Earth is one of the things in the Bhuloka, correct? The moon and the sun are in the Bhuvarloka. So when we indulge them, and when both of all these three entities are in line, it is not anymore just a phenomenon. It is a celestial phenomenon, because the celestials live in the second loka, what we call celestials and devas and all these different beings, higher lokas, higher entities, higher forms. All of them exist. We can't see them, they don't have a physical body maybe, but they do exist, and they live in the celestial realm of Bhuvarloka. So a solar eclipse is a very powerful celestial phenomenon whose effect is across the earth, across the Bhuloka. So, a lot of questions that come to me is, hey, the path of the solar eclipse is not on my continent. Should I follow this? Yes, the path and the light and the shadow of the sun and the, do not fall on you, on where you are. But spiritually, it does affect everyone that live on earth. Astrologically, it does affect everyone that live on earth. Physically, it might not affect, probably because for people in India, you might be just going to sleep and you will sleep through the entire eclipse, so it doesn't affect. You're not going to expose yourself to the harmful sun rays and things like that. Yes, but across the world, there is a worldwide effect in the spiritual realm. So that is why, as spiritual seekers, sadhaks as they call, we wait for a solar eclipse, because when the energy aligns and the portal opens up, it does something to our spiritual body where we can enhance our spiritual advancement exponentially during eclipses. And one of the best way, what is the best thing that we can do during a spiritual phenomenon like a solar eclipse is chant. Listen to chant. If you can't chant, listen to a chant. Vedic chants. Listen, meditate a lot more, maintain silence. Right? Why do we do this? This way, we can remove the impurities that are inside of us to go beyond these sheets and become or experience the self. Like if you all had listened to the satsang knowledge that Gurudev gave today, it was very beautiful. It kind of aligned with what's happening. He talked about Navaratri, but it also applies to the solar eclipse. Like we have three sheets, Anvamala, Karmamala, and Mayamala. These are the Sanskrit terms. These are three sheets of what you can call avarnas. Like there are sheets as in dirt. That's what the typical explanation is, or translation is, a sheet of dirt that is stopping you from realizing that you are the self, right? During eclipse and during Navaratri, which is going to start from tomorrow, very soon for a lot of people in India, these times are very powerfully energized to enhance the results of our spiritual practices. I don't remember the last time when a solar eclipse happened a day before Navaratri. And today is also a very powerful day. It is also called Mahalaya Amavasya, a day of gratitude, to show gratitude to our ancestors, Pitrus. This Amavasya is where the Pitrus have access to the Bhuloka, because they live in a celestial realm. They are not of this. They actually are allowed to come and visit us in whatever form, to share their blessings with us. So today is a day where we
show our gratitude to our ancestors for all the things that they have done in our life, because of whom we actually have a body and we live in currently. We are living a life comfortably because of the ancestors. And it is very important to have their blessings on us. So today is that new moon day to show our gratitude. So just look at what all things are happening. There is Mahalaya Amavasya, the new moon for the ancestors. There is a powerful solar eclipse happening. And Navaratri is going to start from tomorrow, this night, tomorrow. So I just don't remember a time where all these three came so close together for a spiritual sadhak to use them, right? So if you are here listening to this, if you're here, that you're going to be listening to the chant, give yourself a big pat on your back. You're at the right place. Yeah. So a little bit of astrology or Jyotish for people who understand. Solar eclipse is a time when Rahu rules the world. So you all know Rahu, the north node of the moon and the south moon of the moon, Rahu, Ketu. Probably a lot of you have heard these terms before, but these are the ecliptic point. These are points where the ecliptic path of the sun and the moon rotating around the earth conjoin. So these Rahu and Ketu are Chaya grahas, shadow planets that you can't see by your naked eye, but they do exist. The rishis have found out that these points where Rahu and Ketu are very karmically strong points, and they play a huge role in our daily life. So in a solar eclipse, Rahu is said by the stories of the Puranas that Rahu eats the sun. That is why you see the sun being gobbled up by a dark entity, a shadow. That shadow is called Rahu. There's a big long story. If you can go Google it, you will find that story of the Samutra Manthan, where Rahu and Ketu try to get a little bit of the immortal nectar, Amrita, and the sun and the moon kind of shows them off, and Vishnu cuts the head of the Asura, and the head becomes Rahu, the body becomes Ketu. So Lord Brahma gave a boon to Rahu and Ketu that once, or sometime in a year, you will be allowed to eat the sun and the moon. And these times became solar eclipse and the lunar eclipse. Rahu eating the sun, solar eclipse; Ketu eating the moon, lunar eclipse. It's a story which symbolically has got a lot of meaning. Now, if you notice, the sun is the luminary out there. Without the sun, we can't exist in the Bhuloka, in the earth. And when the sun sets, it is the moon who reflects the light of the sun back to us. So without the light of the moon, we can't exist in the night. So the sun and the moon act like our father and mother. The sun represents the father energy, the discipline. Like when the sun wakes up, we all get up. When the sun sets, we come back home from work. When the sun is up in the highest, that's our lunch time. We eat so that our digestive power is at the max. And when the sun sets and the sun is at the bottom, we go to sleep. So we follow the disciplinary movement of the sun. So the sun is like our father, while the moon is like the mother. She is soft, sweet, full moon. You feel romantic, a lot of emotions. Good, they say moon is connected to our mind, the emotions. So the moon acts like the mother. During a solar eclipse, the sun and the moon are eaten by these shadow planets. So it's literally like we are like an orphan. We don't have a father and a mother. Isn't it challenging at those times? Right? Orphans, their life are not so easy, right? Like that, in the spiritual realm, when the father and mother are eaten by Rahu and Ketu, it's like the two most strongest beneficiary for human or mankind are taken away for some time. So what happens at that time? The energy of Rahu and Ketu rule the world. Rahu equates to chaos. Rahu equates to distortion, away from the natural order. The outcast, that's what they call him. The thief, someone who doesn't fit in the society, that's the Rahu.
right? So when this energy is ruling, a lot of things can happen at the physical realm, at the spiritual realm. At physical realm, will not go into that. People say stock markets crash and this will happen. Some people will fall sick. I'm not going to go into that and put fear into all of you. Just take it from Gurudev, like nothing will happen like that. Don't worry. At the spiritual realm, because the Rahu is ruling, it opens a portal for us to access even more deeper energies. So the best thing that we can do at this time is to use the mantra as a vehicle to channel the energy for us to go inside and deep inside us. Best time to meditate. Best time to take a silence course. Very good time to sit and listen to chants and do japa. Right? So that is what we are going to be doing here right now. So my students and I, we will be presenting a very, very powerful Ganesha chanting called the Ganesha Atharva Sirsham. During the solar eclipse, Gurudev has said Ganesh mantras need to be chanted. Ganesh is the elephant-headed Lord who is the Lord of all obstacles, who is the Lord of all things good and bad. He is the Lord of groups. That's why he is called Ganapati, the Lord of groups, Ganas, right? So when we pray to this energy of Lord Ganesha, the elephant-headed one, what happens is our obstacles are removed. We get re-energized. When I say obstacle, I'm not just talking about your physical obstacle that you're not able to get a car, your house is not thing, your health and promotions and money and stock. It's not just that. Spiritual obstacles. Lord Ganesha, is the Lord of your Mooladhara chakra, the base root chakra. He is the gatekeeper for the Kundalini to rise. Only when Lord Ganesha blesses can the Kundalini even wake up. Right? So we pray to Lord Ganesha during this time of solar eclipse to help us go beyond the obstacles at the mind level. What are the obstacles? Your raga, dvesha, abhinivesha, avidya. You remember the 5 obstacles from Patanjali Yoga Sutras? These are the obstacles. So to let go and relax is the key when you're listening to these chants. So we will be doing live chanting. We will take turns in doing these live chanting of Ganesha Atharva Sirsham, a very powerful mantra from the Atharva Veda. What can you do? At this time, it's best to just sit, listen, and meditate. Just let go. Just let go. If you know how to chant the Ganesha Atharva Sirsham, you're welcome to join, but you can chant in mute. Okay, we will have only one person unmuted and they will take us through the chanting. All the others will be on mute and we will chant. Yeah. After Ganesha Atharva Sirsham, we will do it multiple rounds. We are going to do a japa of Ganesha Atharva Sirsham. So what is japa? Mind loves repetition. It loves to repeatedly think about the same things again and again. We call it cravings and aversions. Even aversions, we keep on doing it again and again. Hey, I don't like that person. I don't like that person. Tomorrow, again, I don't like that person. Mind loves repetition. Gurudev says that's the reason why we go to a lover and we keep saying, I love you again and again. It loves repetition. So in order to take the mind away from repetition, you need to do the opposite of that raga and dvesha in repetition. So that is called japa. Oh mind, you love repetition? Okay, repeat this rather than your raga and dvesha. We will substitute your craving and desires with mantra. Right? So we will present the Ganesha Atharva Sirsham, multiple rounds of it. We'll go again and again to a maximum of at least 21 times, based on how many students of mine can join. I know it's a working day, so we'll see how many times we can do. Maybe 21, maybe 33 times it'll go on. So it'll take at least an hour or two just to complete the chanting. After this, I will present some very strong Vedic mantras like Om Namah Shivaya, where all of us can chant. Right now you were all meditating, listening to this ancient Ganesha mantra. Now we will all chant together Om Namah Shivaya 108 times. Some Dakshinamurti mantra is very important and
needed for solar eclipse. And since Navaratri is starting, I will probably teach you a Durga mantra that you can all chant even during Navaratri. So we'll use the solar eclipse to enhance spiritually, and we will also welcome the Devi Durga, different forms of Durga starting tomorrow, Navratri. So we'll talk a little bit about that. And if we have time towards the end, we will have like a Q&A, we can just open up. And of course, we'll also meditate. We have to meditate. So I'm going to play a guided meditation by Gurudev Sri Ravi Shankar of a solar eclipse meditation. So we recorded, like, he has uploaded a solar eclipse meditation from 2020 during COVID time. So it's there on YouTube. We will all meditate to his voice on a solar eclipse meditation. It's partly Hindi, partly English. So you know how his meditations are, right? He kind of gives the instructions in English and Hindi. If you are new to meditation, all you have to do is sit with your eyes closed, spine erect, comfortably, listen to the instructions, follow it, and let go. The main thing is letting go, right? Okay, great. I think we have talked for at least 20-25 minutes. I hope you're all ready for this powerful session. The peak of the eclipse, where actually the entire sun has been eclipsed, and the ring of fire, they call it the ring of fire. Like the sun is just the rim of the sun alone is there. That happens in like an hour and a half, or maybe an hour, 10 minutes from now. So we will keep chanting until then, and the peak will come towards that time. Yeah, good. All right. So again, welcome to the solar eclipse mantrasana. Enjoy the session. If you can, you be here throughout the sessions, because we will be doing different things as we keep going. It's not just about chanting. You can also participate by with some of the powerful chants that I will introduce after the Ganesha Tarvasirsham. And towards the end, we will do a meditation. We will also have a Q&A, which will be more interesting. So if you can, be here till the end. So for people, I don't know how many people have joined. Oh, we have 232. Wow. Another thing is, this is also being live streamed in YouTube, so that if my Zoom gets overbooked after 500, you can give them the link of my YouTube. I'll post the link. The link is there in the poster that you got, right? The link is there over here. Okay. Now we will get started. Yeah. Benefits of listening to the Ganesha Travasisham, I already told you. Ganesha is the lord of obstacles. Beyond that, especially during a solar eclipse, if you chant and listen to Ganesha Travasisham multiple times, it is said in the text itself, you will get mantra siddhi, meaning you will experience the energy behind the mantra. That's called mantra siddhi. Right? You will really be able to experience the energy sitting on you or blessing you. So that is exactly what we want during the solar eclipse. So Ganesha, if you all have a Ganesha, maybe keep him right next to you, or maybe sit right next to him. You can see a lot of my students have a Ganesha background, or they have a Ganesha idol right next to them. So that'll be great to do. Meditate. If you don't understand what's happening, no worries. Just sit with your eyes closed. Let the sound energize you and meditate as much as you can. Okay. All right. For all my students, I hope you're all ready. You all know the rules. I will start off the Ganesha Tarvasirsham with Shanti Mantra, Ganesha Tarvasirsham, Falashruti for the first time. After that, I will call out the names of the chanters. You start from Namaste Ganapatiya. You don't have to chant Shanti Mantra again and again. You start off from Om Namaste Ganapataye and you end before the Falashruti. Namo Vratapataye Ganapataye. You remember that line, right? You can end with Om Shanti Shanti Shanti. The next person will be called out. You all know what I'm talking about, right? Okay. Gotcha. I will post the
order in which I'm planning to call you all for chanting, but I'm going to keep it dynamic. I will change any time based on how the chanting goes and the energy goes, so you all know. Shall we all start our chant? Good. Okay, let's do an invocatory prayer to the Guru, Ganesha, and Dakshinamurti, and then we'll go into our chant. I know we have a lot of folks here, and I believe a lot of folks from South America has also joined. I hope you all understand English, or you have some arrangements to understand or what's being discussed here. But nevertheless, welcome to the chanting session. Let's get started. We'll all chant Om 3 times and we'll go. Let's take a deep breath in and exhale. Another deep breath in for Om. गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः ॐ गं गणपतये नमः ॐ ग्लौं गणेशाय नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा ॐ श्री महागणपतये नमः ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः जय गुरुदेव ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुं सस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृत्तश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि
त्वमेव केवलं कर्तासि त्वमेव केवलं दर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्त्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपं नादः सन्धानं सगुंहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निचृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः एतदतिर्वशीर्षंयोधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमदीयानो दिवसकृतं पापन्नाशयति प्रातर्धीयानो रात्रिकृतं पापन्नाशयति सायं प्रातः प्रयुञ्जानो पापो पापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दते
इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहात् धास्यति स पापीय भवति सहस्रावर्तनाद्यं यं काममधीते तन्तमनेन साधयेत् अनेन गणपतिमभिषिञ्चते स वाग्मी भवति चतुर्थ्या मनश्नं झपते स विद्यावान् भवति इत्यतर्पणवाक्यं ब्रह्माद्यावरणं विद्यान् पिबेति कदाचनेति यो दूर्वाङ्कुरैर्यजते स वैश्रवणोपमो भवति यो लाजैर्यजते स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजते स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजते स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यक् ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्युपनिषत् ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृत्तश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 Ashwani, you can chant. ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यम् त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरों गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुस्वरूपम् गकारः पूर्वरूपम्
अकारो मध्यम रूपम अनुस्वारश्चान्त्य रूपम बिंदुरुत्तर रूपम नादसंधानम सगुंहिता संधि सैषा गणेश विद्या गणक ऋषि इचरत गायत्री छंदः गणपतिर्देवता। ओम गम गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टयादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लंबोदराय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। ओम शांति शांति शांति। Lalita. ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अचोर्ध्वात्तात् अधरात्तात् सर्व। Did we just lose her? Okay, no problem. Srinath, why don't you chant from the start? ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वां चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं
त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वां चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरों गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्च आन्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं सगुंहिता सन्धिः सैषा गणेशविद्या घनकऋषिः निःसृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषगध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो घनपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः ॐ शान्तिः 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 Lalita, you can continue from the start. From the starting, I will do. ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरों गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निःसृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं
रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। ॐ शान्ति शान्ति शान्तिः। Sam, you can chant. ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादिद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मात् त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं सगुंहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निःसृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्
एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। ॐ शान्ति शान्ति शान्तिः। Hema, you can chant. ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वदो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वा आपदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्य वर्णादीं सदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं सगुंहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निषिद् गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुदाय श्रीवरदमूर्तये नमः। ॐ शान्ति शान्ति शान्तिः। Ranga, you can chant. ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं दर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम्
अवश्रोतारम् अवधातारम् अवधातारम् अवानुचनमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोतरातात् अवदक्षिणातात् अवचोद्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं अवस्थात्रयातीतः त्वं कालत्रय त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो जायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो गणादिं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अद्येन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं सगंहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निश्चिद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं जायति यो नित्यं स योगी योगिनां वरः नमो रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते तुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः ॐ शान्ति शान्ति शान्तिः Girish, you can go next. ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः
त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं सगुंहिता सन्धिः सैषा गणेश विद्या गणक ऋषिः निच्छृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः ॐ शान्तिः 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 Ashit, you are next. ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अव त्वं माम् अव वक्तारम् अव श्रोतारम् अव दातारम् अव धातारम् अवानुजानमव शिष्यम् अव पश्चात्तात् अव पुरस्तात् अवोत्तरात्तात् अव दक्षिणात्तात् अव चोर्ध्वतात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं
त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितम् तारेण ऋद्धम् एतत्तव मनुष्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् सगुंहिता सन्धिः सैषा गणेशविद्या गणक ऋषिः निचद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय वरदमूर्तये नमः ॐ शान्ति शान्ति शान्तिः Shalini. ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दारुतिरोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं त्वत्तो जायते सर्वं जगदं त्वत्तः सृष्टति सर्वं जगदं त्वयि लयमेष्यति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्य वर्णादीं सदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुस्वरूपम् अकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्
एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनामरः नमो व्रातपते नमो गणपते नमः व्रतपते नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसाय वरदमूर्तये नमः ॐ शान्ति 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 दिव्या ॐ नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं हृदं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अव श्रोतारम् अव दातारम् अव धातारम् अवानूचानमवशिष्यम् अव पश्चात्तात् अव पुरस्तात् अवोत्तरात्तात् अव दक्षिणात्तात् अव चोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो गणादिं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं सगंहिता सन्धिः सौषा गणेशविद्या गणकऋषिः निजृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्तेऽस्तु लम्बोदरा एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः ॐ शान्ति शान्ति शान्तिः Rani, Rani इधर कब Rani कब इधर रम्या ॐ नमस्ते गणपतये
त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवः पश्चात्तात् अवः पुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्थस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणाधिं पूर्वमुच्चार्य वर्णाधींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं सगुंहिता सन्धिः सैषा गणेश विद्या गणक ऋषिः निसृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्याधौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः ॐ शान्ति शान्ति शान्तिः Rama. ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववत्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम्
अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं जिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि आत्मदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्तमिन्द्रस्तमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो गणादीं पूर्वमुच्चार्य वर्णादीं सदनन्दरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नाथः सन्धानं सगुंहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निचुत्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुधाय वरदमूर्तये नमः ॐ शान्ति शान्ति शान्तिः Lavanya. ॐ नमस्ते गणपतये त्वमैव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवाणोचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः
त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं सगुंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः ॐ शान्ति शान्ति शान्तिः लीला ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्त्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयलयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो निलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरम् गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः
अर्थे एन्तुलसितं तारेण रथम् एतत्तव मनुस्वरूपं ककारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्च आन्त्यरूपम् बिन्दुरुतररूपम् नारसन्धानं सगुंहिता सन्धिः सायेषा गणेशविद्या कनकऋषिः नित्रिक्तायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं प्रदं च वरदं हस्तैर्बिभ्राणं पूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय वरदमूर्तये नमः ॐ शान्ति शान्ति शान्तिः कृष्ण ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धं एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं सगुंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निचुद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः
एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम शांति शांति शांति। महेश। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वा आक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् घनादिं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः एन्दुलसितं तारेण ऋद्धम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्तानं सगुंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निचुद्गायत्री छन्द गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। ॐ शान्ति शान्ति शान्तिः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि
अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वां चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वां चत्वारि वाक् पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वां चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् घनादिं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धं ये तत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं सगुंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निसृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो घनपतये नमः प्रमथपतये नमस्ते लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः ॐ शान्ति शान्ति शान्तिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्त्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मसि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठते सर्वं जगदिदं त्वयि लयमेष्यते सर्वं जगदिदं त्वयि प्रत्येते त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यम् त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम्
त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपं नादः सन्धानं सगुंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निचृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः ॐ शान्ति शान्ति शान्तिः सुमति ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वन्वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुस्वरूपं गकार
उकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः शैषा गणेशविद्या गणकऋषिः निचृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। ॐ शान्ति शान्ति शान्तिः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृत्तश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं दर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवादरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भुवस्वरो गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं
गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् सगुंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निसृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ठ्याधौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। एतदतिर्वशीर्षञ्योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते। सायमदीयानो दिवसकृतं पापन्नाशयते प्रातरदीयानो रात्रिकृतं पापन्नाशयते सायं प्रातः प्रयुञ्जानो पापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दते इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्धास्यति स पापीयान् भवति सहस्रावर्तनाद्यं काममधीते तन्तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यात्मनश्नं जपति स विद्यावान् भवति इत्यतर्वणवाक्यं ब्रह्माद्यावरणं विद्यान् पिबेति कदाचनेति यो दूर्वाङ्कुरैर्यजते स वैश्रवणोपमो भवति यो लाजैर्यजते स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजते स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजते स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यक् ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं भेद इत्युपनिषत्। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृत्तश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। So we have completed 21 rounds of Ganesha Tarvasirsham. It is a blessing of Ganesha that we were able to actually start this and also complete 21 times. We've been chanting for almost an hour and 45 minutes of multiple people chanting and taking turns and invoking Ganesha and his energy. So now what we'll do is we'll do japa of a mantra for Lord Dakshinamurti. So Dakshinamurti is a form of Lord Shiva who came down in order to pass on the ancient knowledge to the rishis. This is the form of Lord Shiva who gave the ancient seers, the Saptarishis,
and Devi Parvati, the knowledge that was kept a secret. This knowledge was given to the rishis, asking them to spread to the world, spread to the people, spread to human mankind, so that the knowledge can be used for evolution, spiritual evolution. This knowledge was transferred in silence. So Lord Dakshinamurti sat down facing south, and hence the name Dakshinamurti. Dakshina meaning direction south, the southern direction. Murti means form. Dakshinamurti means the Lord who took the form facing the south. So why south? What is so important? What is so special about the southern direction? Southern direction is ruled by a devata called Yama. His other name is Dharmaraja, Yama. Lord Yama is the Lord of Death according to the Sanatana Dharma in Vedic culture. Lord Yama is the Lord who rules over death, meaning he is in charge of taking over the souls after they drop the body to the right place where they have to be based on your karmas, whether you have done punya or papa, whether you have committed good karmas or bad karmas. He is responsible for, he is the governor of making sure you reach the right place after death. So Lord Emma is supposed to be fearful, and he rules the southern direction. So it is said the southern direction is the direction of death. So when Lord Shiva came down and sat facing south, it symbolically means that the knowledge which was given by Lord Dakshinamurti helps you cross over death. So what is that one thing that we have or we can use to cross over death? It's knowledge. What knowledge? Apara Vidya, spiritual knowledge, self-knowledge, Atma Gyan, Brahma Gyan. So symbolically, the picturization of Dakshinamurti is he sits under a banyan tree and he passes on the knowledge to the rishis. What is that keeps us from being born again and again in this earth? It is our desires. It is our likings. It is our cravings and aversions, raga, dvesha. And behind that is our ego, which feels so happy when it gets whatever it likes, and it feels so bad or down whenever it gets something that it doesn't like. It is that feeling of I-ness, the ego, which actually makes us being born on this earth again and again. The cycle of life and death is because of our desires. Why do we get caught up in these desires? Because of our ignorance of the self. So Lord Dakshinamurti, the knowledge that comes from him, grants you self-knowledge. So Rahu, the planet which eclipses the sun, represents your desires. So he is one of the reasons why we are born on this earth, because of our desires. So when he eclipses the sun, which represents our self, sun is also representing our Atma, self. Who needs to be prayed? Who needs to come down in order to give us the knowledge to get over this eclipse? It's Lord Dakshinamurti. So we will do a mantra, a japa of 108 times of a particular mantra called Dakshinamurti Moola Mantra. So the mantra will go like this. So I have it here in the screen if you all can see it. This is called Lord Dakshinamurti Moola Mantra. I have it in Sanskrit, Devanagari as well as in English. The mantra goes by this way. Om
Namo Bhagavate Dakshinamurtaye. Oh, in the Devanagari, you can see it looks like it's Marteye. It's actually Murteye. The Badiyuki Matra is just below it. Om Namo Bhagavate Dakshinamurtaye Mahyam Medham Prajnam Prayacha Swaha. O Lord Dakshinamurti, may you give us the intellect, the abilities, the consciousness, and enliven that in us so that we get this self-knowledge. That's kind of the literal translation, right? So I'll chant the mantra 108 times. You all can chant along with me in mute. I'll chant the mantra 3 times for the people who are new, who don't know this mantra, so that you get the way that we will be chanting this. So first time. Om Namo Bhagavate Dakshinamurteye Mahyam Medham Pragyam Prayacha Swaha. Om Namo Bhagavate Dakshinamurteye Mahyam Medham Pragyam Prayacha Swaha. Om Namo Bhagavate Dakshinamurtaye Mahyam Medham Pragyam Prayacha Swaha. Okay, now we will do a japa of this 108 times out loud. Om Namo Bhagavate Dakshinamurtaye Mahyam Medham Pragyam Prayacha Swaha. Om Namo Bhagavate Dakshinamurtaye Mahyam Medham Pragyam Prayacha Swaha. Om Namo Bhagavate Dakshinamurtaye Mahyam Medham Pragyam Prayacha Swaha. Om Namo Bhagavate Dakshinamurtaye Mahyam Medam Pragyam Prayacha Swaha. Om Namo Bhagavate Dakshinamurtaye Mahyam Medham Pragyam Prayacha Swaha. Om Namo Bhagavate Dakshinamurtaye Mahyam Medham Pragyam Prayacha Swaha. Om Namo Bhagavate Dakshinamurtaye Mahyam Medham Pragyam Prayacha Swaha. Om Namo Bhagavate Dakshinamurtaye Mahyam Medam Pragyam Prayacha Swaha. Om Namo Bhagavate Dakshinamurtaye Mahyam Medam Pragyam Prayacha Swaha. Om Namo Bhagavate Dakshinamurtaye Mahyam Medam Pragyam Prayacha Swaha. Om Namo Bhagavate Dakshinamurtaye Mahyam Medham Pragyam Prayacha Swaha. Om Namo Bhagavate Dakshinamurtaye Mahyam Medam Pragyam Prayacha Swaha. Om Namo Bhagavate Dakshinamurtaye Mahyam Medham Pragyam Prayacha Swaha. Om Namo Bhagavate Dakshinamurtaye Mahyam Medham Pragyam Prayacha Swaha. Om Namo Bhagavate Dakshinamurtaye Mahyam Medham Pragyam Prayacha Swaha. Om Namo Bhagavate Dakshinamurtaye Mahyam Medam Pragyam Prayacha Swaha. Om Namo Bhagavate Dakshinamurtaye Mahyam Medham Pragyam Prayacha Swaha. Om Namo Bhagavate Dakshinamurtaye Mahyam Medham Pragyam Prayacha Swaha. Om Namo Bhagavate Dakshinamurtaye Mahyam Medam Pragyam Prayacha Swaha. Om Namo Bhagavate Dakshinamurtaye Mahyam Medam Pragyam Prayacha Swaha. Om Namo Bhagavate Dakshinamurtaye Mahyam Medam Pragyam Prayacha Swaha. Om Namo Bhagavate Dakshinamurtaye Mahyam Medam Pragyam Prayacha Swaha. Om Namo Bhagavate Dakshinamurtaye Mahyam Medham Pragyam Prayacha Swaha.
ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये
मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां
प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा. We'll do Om Namah Shivaya now. Regular Om Namah Shivaya 108 times. We'll follow that with a Durga mantra. After praying to the Father of the soul, we pray to Devi, welcoming her for the Navaratri. And after that, we will do Gurudev's meditation and we'll end the session. Okay. So let's do Om Namah Shivaya. So before that, I'll do the Dhyanam for it, meaning a preparatory ritual for chanting Om Namah Shivaya. So while I do the Dhyanam, you all can do alternate nostril breathing as a way of preparing for Om Namah Shivaya. Om Apyayanto Mamangani Vak Pranas Chakshuhu Shotramatho Balam Indriyani Cha Sarvani Sarvam Brahmopanishadam Maham Brahma Nirakurya Mama Brahma Nirakaroda Nirakaranamastua Nirakaraname Astu Tadatmani Nirtaye Upanishatsu Dharmaste Mai Santu Te Mai Santu Om Shanti Shanti Shanti. So we are praying, this is called the Atri Shanti Mantra. Since we all follow Gurudev Shri Shri Ravi Shankar and he is of the Atri Gotra, this is a beautiful mantra from Atri Maharishi for Shanti, which just says, may our limbs, speech, the prana, air, eyes, ears, strength, and all the senses be fully developed so that all that is revealed by the Upanishads, that is the Brahman, that can be heard and experienced. May I never be denied this Brahman, the self. May Brahman never disown me. Let there be no repudiation from the Brahman. Let there be no infidelity from my side. Be true to my search of this ultimate Brahman. May all the dharmas which are extolled in the Upanishads shine inside of me. Who am I? I am nothing but an intent on knowing the self. So may all this knowledge shine in me. Om Shanti Shanti Shanti. Right? So it's a very beautiful mantra by Atri Maharishi for going towards the self, the ultimate Brahman. Now we'll chant a quick Mangala Charanam before we chant. Om Adhyatamangalam Ajata Samana Bhavamarya Tamisha Majaramaratmadevam Panchananam Prabala Panchavinodashilam Sambhavayam Manasi Shankaram Ambikesham. This is a Mangala Charanam which we say we pray and meditate upon the Lord Shankara, who is nothing but the Lord of Ambika, who is always auspicious. Anything that has a start and an end starts from is nothing but Shankara.
He is Ajata, meaning he is unborn. He is also the same for everyone. He's got the same love, unconditional love for everyone. He's got the welfare of mankind as his main responsibility. He is the best recourse, free from every bondage that includes birth and death. He is the self illumination, which means he is the enlightened master himself. He is got 5 faces, which is nothing but representing the 5 pancha tattvas, the 5 great elements, space, earth, air, water, earth, what did I miss? Fire, right? And he is the one who can remove all the sins that we have accrued, because of which we are all born here. To that Shankara, to that Shiva, to that aspect of Shiva, I bow down and I meditate upon him. That is the meaning of this Mangalacharanam. Okay. Om Jhum Sapyam Veda Vyasaya Namas Jhum Om Hare Rama Krishna Padmasanastam Shivadam Ganga Chandrakalanvitam Vamorrushti-shaktya cha Virajanta-mahaganaihi Mrigatam-kadaram Devam Varadabhaya-panikam Sad-anugrah-kartaram Sadashivanusmaran Dhyayet Maheshwaran Devam Shvetavarnam Chaturpuram Trishulam Dhambarum Chaiva Katvangave Kapalajam Karir-dadhanam Varadam Nagayekyo-pavitinam Basma-bhushita Sarvangam Panchavaktram Trilochanam Girishantam Vrisharudam Shivantam Somanatam Om Vidyudhyam Samaprabham Mrigapatis Kandastitam Bhishanam Kanya Bifkaravala Keta Vilasad Dasta Birasevitam Hastaischakra-gadasiketa Vishikancha Chapam Gunam Tarchanim Vibhranam Manalatmikam Shashidaram Durgam Trinetram Bhaje. These are just prayers to Somanatha, a form of Lord Shiva, a Jyotirlinga, and to Durga Devi, giving us permission to chant Om Namah Shivaya. This is just a preparatory ritual to chant, which is the greatest of all mantras for mankind. Along with the Savitur Gayatri, it is the Panchakshari or Shadakshari, Om Namah Shivaya. Om. So we'll chant Om Namah Shivaya together 108 times, followed by Durga Mantra 108 times, and then we'll meditate with Gurudev. Om Namah Shivaya. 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 Om Namah Shivaya.
Om Namah Shivaya. Om Namah Shivaya. Om Namah Shivaya. Om Namah Shivaya. Om Namah Shivaya. Om Namah Shivaya. Om Namah Shivaya. Om Namah Shivaya. Om Namah Shivaya. Om Namah Shivaya. Om Namah Shivaya. Om Namah Shivaya. Om Namah Shivaya. Om Namah Shivaya. Om Namah Shivaya. So now we'll follow a mantra to the Divine Mom, Mother Durga, welcoming her for the Navaratri. The shortest mantra that we can do for her is a very simple mantra. Om Dum Durgayai Namah. Om Dum Durgayai Namah. Om Dum Durgayai Namah. Okay, this is a very powerful mantra to Durga that can invite the blessings of the Divine Mother. And Durga is the one who keeps away the effects of Rahu. If there is one god or goddess that you have to pray to get out of the clutches of the effects of Rahu or Ketu, or mainly Rahu, in your Jyotish chart, in your life, it is Durga. She is the one who can keep the chaos in control. Right? When all the different rhythms in the nature are going in harmony with each other, then you will see there is harmony in everything that we do. In all the mankind's life, in all the human beings, in all the animals, in the nature, you will see there is a harmony in life. In nature, everything is smooth, everything is successful and all that. When a new distortion is introduced, which disturbs these harmonies of the rhythms in nature, and when these distortions increase beyond a particular threshold, then even the deities who are the governors of this harmony are out of place, meaning they need help. They can't control this distortion and the chaos that comes as a side effect. So when all their rhythms are in disharmony, when even the gods cannot do anything, Brahma, Vishnu, Rudra, Maheshwara, they are also helpless when this distortion has taken over too much. And this distortion is represented as an asura, Mahishasura. Different names, they come in different names. Right? When that chaos is too much in the world, then there is only one energy which needs to be brought in order to help quell that distortion. And that energy is nothing but the summum bonum of all the rhythms that are there in the nature. And she is called Durga. When all the Shaktis of all the Devas and the Devis are put together and they invoke this ultimate, very powerful energy to come and help them quell this chaos, she comes down as a form of Durga, and there are many forms that she takes. Kali, Tripura Sundari, Kalaratri, this, that, lot of forms. But the summation of all these forms, we pray to her as one of the forms called Durga. So, right beyond the Pitru Paksha, the 14 days of where we pray to our ancestors and thank them, followed by a very powerful eclipse on the axis of Virgo and Pisces, comes Navaratri. And this Navaratri, during the Krodhi Samvatsara, the Devi is coming in the form of Durga wearing an yellow sari,
riding her beautiful lion. So there's a lot of troubles that are going on across the world right now. And I hope by the advent of Navratri starting tomorrow, that she comes and blesses all of us and helps us give the energy to deal with all that chaotic things that are going on right now, whether it is health problems, work problems, relationship problems, mental problems, financial problems, anything that is going on. The light at the end of the tunnel is the one that is coming towards us riding her lion, and that is Durga. So let's pray to her by doing a japa of Durga mantra. Following that, we will go into a meditation by Gurudev. So again, 3 times this mantra for people who don't know. It's very simple. Om Dum Durgayai Namah. Om Dum Durgayai Namah. Om Dum Durgayai Namah. Anyone who's going through a tough Rahu Dasha, Rahu, a lot of conflicts because of the Rahu energy in your chart, in your life, this is a very powerful mantra that you can do japa on. And even during Rahu Kala, if you want to start something auspicious, which is kind of said not to do, after doing this mantra, you can go ahead and start. Right now, it is actually Rahu Kala in Austin, in Central Time Zone. So it is perfect time to pray to Durga. So we will chant Om Dhum Durgaya Namah 108 times. Om Dum Durgayai Namah. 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 Om Dhum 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 Om Dhum Om Dhum Om Dhum Om Dhum Om Dhum Durgayai Namah. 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 We'll finish with the dhyana mantra to close off the japa, and then we'll go into meditation. Om Nagendraharaya Trilochanaya Basmangaragaya Maheshwaraya Nityaya Shuddhaya Digambharaya Tasmai Nakaraya Namah Shivaya. Mandagini Salila Chandana Charchitaya Nandishwara Pramatanata Maheshwaraya Nityaya
मन्दारपुष्पबहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय। शिवाय गौरीवदनाब्जवृन्दसूर्याय दक्षध्वरनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय। वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय। यज्ञस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगंबराय तस्मै यकाराय नमः शिवाय। ॐ आप्यायन्तु ममङ्गानि वाक्प्राणश्चक्षुः श्रोत्रमतो बलमिन्द्रियाणि च सर्वाणि। सर्वं ब्रह्मोपनिषदं माहं ब्रह्म निराकुर्यामा मा ब्रह्म निराकरोद निराकरणमस्त्व निराकरणमे अस्तु तदात्मनि निरतये उपनिषत्सु धर्मास्ते मयि सन्तु ते मयि सन्तु। ॐ शान्ति शान्ति शान्तिः। हरिः ओम। हैं भक्ति भाव से ध्यान में उतरना है। बहुत सरल है। आराम से बैठ जाइए। रीढ़ की हड्डी सीधा रखें, आंखें बंद रखें। 3 बार ओंकार का ध्वनि करते हैं। आंखें बंद रखिए। लेट्स कीप आवर आईज क्लोज्ड। इस वक्त सूर्य चंद्रमा एकदम हमारे सिर के ऊपर एक लाइन पर हैं। सूर्य की रश्मि, चंद्रमा की किरण दोनों हम पर इस वक्त पड़ रही हैं। This moment both sun and moon are together with the earth and the rays are falling on our head. यह शुभ ही होगा, यह शुभ ही होगा। This is auspicious. Let us sit with our spine erect, eyes closed. सूर्य ग्रहण के इस अवसर पर हम शांत होकर बैठे। This moment of solar eclipse, let's relax, sit with our eyes closed and feel the grace of the divine all around us. हम ईश्वर के कृपा सागर में इस वक्त बैठे हैं और इसमें सारे ग्रह नक्षत्र सब कुछ मंगल ही करेंगे। These moments when we are sitting
in an ocean of grace, all auspicious things will happen to us, will keep happening to us. With a smile, just relax and repose. मुस्कान के साथ विश्राम करें. Honor the earth element, the entire globe and your body. पृथ्वी तत्व को सम्मान करे, सत्कार करे, वह हमारे शरीर भी है उसी का अंग. वह पृथ्वी तत्व हमारे शरीर में भी है. गहरी सांस लीजिए और छोड़िए. टेक ए डीप ब्रेथ इन एंड लेट गो. ऑनर द अर्थ एलिमेंट. जहाँ देखो वहाँ पानी. ऊपर बादल के रूप में जल तत्व है, शरीर में जल तत्व है. 70% ही हमारे शरीर में, 70% हमारे शरीर में जल तत्व है. और इस पृथ्वी के ऊपर नीचे भी जल है. इस जल तत्व को सम्मान करें. मन ही मन जल तत्व के साथ एकता अनुभव करें. There is water everywhere. There is water in the clouds, in the atmosphere, above the ground and below the ground, and in our body. Feel the oneness with the water element and honor the water element. Another deep breath in and let go. एक और गहरी सांस लीजिए और छोड़ें. सूरज भी अग्नि तत्व का अंग है. वातावरण में अग्नि तत्व है, शरीर में अग्नि तत्व है, पृथ्वी के भीतर और ऊपर भी अग्नि तत्व है. अग्नि तत्व को सम्मान करें, उसके साथ एकत्व महसूस करते हुए. Feel, honor the fire element, the energy, by feeling one with it. Every cell of our body has its energy as fire element. Beneath the earth, above the earth, and in the sun, there is fire element. Honor this energy of fire element by feeling one with it. एक और गहरी सांस लीजिए और छोड़ें. वायु तत्व हमारे चारों ओर है, हमारे भीतर है,
हमारे ऊपर है और पृथ्वी के नीचे भी वायु तत्व है, गैस है। Air element is all around us and inside of us. It is above us and also under the ground. There is gas. Feel this oneness with air element and honor it by doing so. इस वायु तत्व को भी सम्मान करें। हमारे भीतर बाहर पृथ्वी के अंदर सब जगह वायु तत्व है और पवन पुत्र वायु के ही पुत्र है हनुमान जी, वे भी हमारे साथ है। इसी वक्त एक दीर्घ श्वास लें, टेक ए डीप ब्रेथ इन, मुस्कुराते मुस्कुराते सांस लें और रोकें, होल्ड द ब्रेथ विथ अ स्माइल एंड रिलैक्स, स्टॉप होल्डिंग। वायु तत्व को भी सम्मान करें। तादात्म्य या एकता अनुभव करते हुए हमारे शरीर के भीतर बाहर सब जगह आकाश तत्व है। हमारा मन ही आकाश है, चेतना भी चिदाकाश ही है। Our body is in ether and ether is in our body. Our mind also belongs to the ether. Consciousness is part of the ether element. It's present everywhere in the universe. Honor the ether element by feeling one with it, becoming one with it. आकाश तत्व के साथ तादात्म्य करते हुए विश्राम करें। एक और गहरी सांस लीजिए और विश्राम करें। एक और गहरी सांस लीजिए और धीरे धीरे सांस छोड़िए। सभी चिंताओं को समर्पण कर दें और सभी इच्छाओं को भी, और विश्राम करें। Offer all your worries to the universal mind, the divinity, and offer all your wishes too, and repose, being free. इसी वक्त मुक्त होके, निश्चिंत होके विश्राम करें।
Om Shanti Shanti Shanti. Slowly and gradually you may open your eyes. धीरे धीरे आंखें खोल सकते हो. कितने लोग शामिल हुए हैं आज अभी? Jai Gurudev. Were you all able to meditate? Yes? Yes. Yeah? Good. Jai Gurudev. Okay. So that kind of brings us to an end.